एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्। एकिदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्।
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्
एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम् एकदन्तं महाकायं तं वन्दे शत्रुहारिकं भक्ताभयंकरं देवं गणनाथं नमाम्यहम्।